श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। मुमोच च शिलाशैलो विशाला सुमनशिलाः मुमोच च शिलाशैलो विशाला सुमनशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरवानलः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः मुमोच शिलाशैलो विशाला सुमनशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्ठानि भूतानि विनेदुर्विकृतैश्वरैः गुहाविष्ठानि भूतानि विनेदुर्विकृतैश्वरैः गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः समः सत्त्वसन्नादः शैलपीडा निमित्तजः समः सत्त्वसन्नादः शैलपीडा निमित्तजः पृथ्वीं पूरयामास दिशश्चोपवनानि च पृथ्वीं पूरयामास दिशश्चोपवनानि च समः सत्त्वसन्नादः शैलपीडा निमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः पृथुभिः सर्पा व्यक्तस्वस्तिकलक्षणैः शिरोभिः पृथुभिः सर्पा व्यक्तस्वस्तिकलक्षणैः त्वमन्तः पावकं घोरम् ददंशुर्दशनैशिलाः वमन्तः पावकं घोरम् ददंशुर्दशनैशिलाः शिरोभिः पृथुभिः सर्पा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरम् ददंशुर्दशनैशिलाः तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्ज्वलुः पावको दीप्ता बिबिदुश्च सहस्रधा जज्ज्वलुः पावको दीप्ता बिबिदुश्च सहस्रधा
सदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्ज्वलुः पावको दीप्ता विविदुश्च सहस्रदा यानि चौषधजालानि तस्मिन् जातानि पर्वते तस्मिन् जातानि पर्वते यानि चौषधजालानि तस्मिन् जातानि पर्वते तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानां न शेकुश्शमितुं विषम् विषघ्नान्यपि नागानां न शेकुश्शमितुं विषम् यानि चौषधजालानि तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानां न शेकुश्शमितुं विषम् विद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः विद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः प्रस्ता विद्याधरा तस्माद् उत्पेतु स्त्रीगणैः सह प्रस्ता विद्याधरा तस्माद् उत्पेतु स्त्रीगणैः सह विद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्पेतु स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासवभाजनम् पानभूमिगतं हित्वा हैममासवभाजनम् पात्राणि च महार्हाणि करकांश्च हिरण्मयान् पात्राणि च महार्हाणि करकांश्च हिरण्मयान् पानभूम्यगतं हित्वा हैममासवभाजनम् पात्राणि च महार्हाणि करकांश्च हिरण्मयान् लेख्यानुचावचान् भक्ष्यान् मांसानि विविधानि च लेख्यानुचावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून् आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून् लेख्यानुचावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून् कृतकण्ठगुणाक्षीभा रक्तमाल्यानुलेपनाः कृतकण्ठगुणाक्षीभा रक्तमाल्यानुलेपनाः रक्ताक्षा पुष्कराक्षाश्च गगनं प्रतिपेदिरे रक्ताक्षा पुष्कराक्षाश्च गगनं प्रतिपेदिरे कृतकण्ठगुणाक्षीभा रक्तमाल्यानुलेपनाः
रक्ताक्षा पुष्कराक्षाश्च गगनम् प्रतिपेदिरे हारनूपुरकेयूर हारनूपुरकेयूर पारिहार्यधरा स्त्रियः पारिहार्यधरा स्त्रियः हारनूपुरकेयूर हारनूपुरकेयूर पारिहार्यधरा स्त्रियः पारिहार्यधरा स्त्रियः विस्मिता सस्मितास्तस्तुः विस्मिता सस्मितास्तस्तुः आकाशे रमणैः सह आकाशे रमणैः सह विस्मिता सस्मितास्तस्तुः विस्मिता सस्मितास्तस्तुः आकाशे रमणैः सह आकाशे रमणैः सह हारनूपुरकेयूर पारिहार्यधरा स्त्रियः विस्मिता सस्मितास्तस्तुः आकाशे रमणैः सह दर्शयन्तो महाविद्याम् दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः विद्याधरमहर्षयः दर्शयन्तो महाविद्याम् दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः विद्याधरमहर्षयः सप्रियास्तस्थुराकाशे सप्रियास्तस्तुराकाशे वीक्षाम् चक्रुश्च पर्वतम् वीक्षाम् चक्रुश्च पर्वतम् सप्रियास्तस्थुराकाशे सप्रियास्तस्तुराकाशे वीक्षाम् चक्रुश्च पर्वतम् वीक्षाम् चक्रुश्च पर्वतम् दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः सप्रियास्तस्तुराकाशे वीक्षाम् चक्रुश्च पर्वतम् शुश्रुवुश्च तदा शब्दम् शुश्रुवुश्च तदा शब्दम् ऋषीणाम् भावितात्मनाम् ऋषीणाम् भावितात्मनाम् शुश्रुवुश्च तदा शब्दम् शुश्रुवुश्च तदा शब्दम् ऋषीणाम् भावितात्मनाम् ऋषीणाम् भावितात्मनाम् चारणानाम् च सिद्धानाम् चारणानाम् च सिद्धानाम् स्थितानाम् विमलेम्बरे स्थितानाम् विमलेम्बरे चारणानाम् च सिद्धानाम् चारणानाम् च सिद्धानाम् स्थितानाम् विमलेम्बरे स्थितानाम् विमलेम्बरे शुश्रुवुश्च तदा शब्दम् ऋषीणाम् भावितात्मनाम् चारणानाम् च सिद्धानाम् स्थितानाम् विमलेम्बरे एष पर्वतसङ्काशो एष पर्वतसङ्काशो हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः एष पर्वतसङ्काशो एष पर्वतसङ्काशो हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः तितीर्षति महावेगः तितीर्षति महावेगः सागरम् मकरालयम् सागरम् मकरालयम् तितीर्षति महावेगः तितीर्षति महावेगः सागरम् मकरालयम् सागरम् मकरालयम् एष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितीर्षति महावेगः सागरम् मकरालयम् रामार्थम् वानरार्थम् च रामार्थम् वानरार्थम् च चिकीर्षन् कर्म दुष्करम् चिकीर्षन् कर्म दुष्करम् रामार्थम् वानरार्थम् च रामार्थम् वानरार्थम् च चिकीर्षन् कर्म दुष्करम् चिकीर्षन् कर्म दुष्करम् समुद्रस्य परम्पारम् समुद्रस्य परम्पारम् दुष्प्रापम् प्राप्तुमिच्छति दुष्प्रापम् प्राप्तुमिच्छति समुद्रस्य परम्पारम् समुद्रस्य परम्पारम् दुष्प्रापम् प्राप्तुमिच्छति दुष्प्रापम् प्राप्तुमिच्छति रामार्थम् वानरार्थम् च चिकीर्षन् कर्म दुष्करम् समुद्रस्य परम्पारम्
दुष्प्रापम् प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनाम् इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनाम् तमप्रमेयं ददृशुः पर्वते वानरर्षभम् तमप्रमेयं ददृशुः पर्वते वानरर्षभम् इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनाम् तमप्रमेयं ददृशुः पर्वते वानरर्षभम् दुधुवे च रोमाणि चकम्पे चाचलोपमः दुधुवे च रोमाणि चकम्पे चाचलोपमः ननादसु महानादम् समहानिवतो यदः ननादसु महानादम् समहानिवतो यदः दुदुवे च रोमाणि चकम्पे चाचलोपमः ननादसु महानादम् समाहादिवयो यदः आनुपूर्वेण वृत्तं च लाङ्गूलं रोमभिश्चितम् आनुपूर्वेण वृत्तं च लाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् आनुपूर्वेण वृत्तं च लाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः ददृशे गरुडेनेव ह्रियमाणो महोरगः तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहु संस्तम्भयामास महापरिघसन्निभौ बाहु संस्तम्भयामास महापरिघसन्निभौ ससाद च कपिकट्या चरणौ सञ्चुकोच च ससाद च कपिकट्यां चरणौ सञ्चुकोच च बाहु संसंवयामास महापरिघसन्निभौ ससाद च कपिकट्यां चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधराम् संहृत्य च भुजौ श्रीमान् तथैव च शिरोधराम् तेजः सत्त्वं तथा वीर्यम् आविवेश स
वीर्यवान् आविवेश स वीर्यवान् तेजः सत्त्वं तथा वीर्यम् तेजः सत्त्वं तदा वीर्यम् आविवेश स वीर्यवान् आविवेश स वीर्यवान् संहृत्य च कुजौ श्रीमान् तथैव च शिरोधराम् तेजः सत्त्वं तदा वीर्यम् आविवेश स वीर्यवान् मार्गमालोकयन् दूराद् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः ऊर्ध्वं प्रणिहिते क्षणः मार्गमालोकयन् दूराद् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः ऊर्ध्वं प्रणिहिते क्षणः रुरोधहृदये प्राणान् रुरोधहृदये प्राणान् आकाशम् अवलोकयन् आकाशम् अवलोकयन् रुरोधहृदये प्राणान् रुरोधहृदये प्राणान् आकाशम् अवलोकयन् आकाशम् अवलोकयन् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः रुरोधहृदये प्राणान् आकाशम् अवलोकयन् पद्भ्यां दृढमवस्थानम् पद्भ्यां दृढमवस्थानम् कृत्वा स कपिकुञ्जरः कृत्वा स कपिकुञ्जरः पद्भ्यां दृढमवस्थानम् पद्भ्यां दृढमवस्थानम् कृत्वा स कपिकुञ्जरः कृत्वा स कपिकुञ्जरः निकुञ्जकर्णौ हनुमान् निकुञ्जकर्णौ हनुमान् उत्पतिष्यन् महाबलः उत्पतिष्यन् महाबलः निकुञ्जकर्णौ हनुमान् निकुञ्जकर्णौ हनुमान् उत्पतिष्यन् महाबलः उत्पतिष्यन् महाबलः पद्भ्यां दृढमवस्थानम् कृत्वा स कपिकुञ्जरः निकुञ्जकर्णौ हनुमान् उत्पतिष्यन् महाबलः वानरान् वानरश्रेष्ठ वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् इदं वचनमब्रवीत् वानरान् वानरश्रेष्ठ वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् इदं वचनमब्रवीत् यथा राघव निर्मुक्तः यथा राघव निर्मुक्तः शरश्वसन विक्रमः शरश्वसन विक्रमः यथा राघव निर्मुक्तः यथा राघव निर्मुक्तः शरश्वसन विक्रमः शरश्वसन विक्रमः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघव निर्मुक्तः शरश्वसन विक्रमः गच्छेतद् गच्छेतद् वद्गमिष्यामि वद्गमिष्यामि गच्छेतद्वद्गमिष्यामि गच्छेतद्वद्गमिष्यामि लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् गच्छेतद्वद्गमिष्यामि गच्छेतद्वद्गमिष्यामि लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् न हि द्रक्ष्यामि यदि ताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायां जनकात्मजाम् लङ्कायां जनकात्मजाम् न हि द्रक्ष्यामि यदि ताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायां जनकात्मजाम् लङ्कायां जनकात्मजाम् गच्छेतद्वद्गमिष्यामि लङ्कां रावणपालिताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन अनेनैव हि वेगेन गमिष्यामि सुरालयम् गमिष्यामि सुरालयम् अनेनैव हि वेगेन अनेनैव हि वेगेन गमिष्यामि सुरालयम् गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीताम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि कृतश्रमः न द्रक्ष्यामि कृतश्रमः यदि वा त्रिदिवे सीताम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि कृतश्रमः न द्रक्ष्यामि कृतश्रमः अनेनैव हि वेगेन
गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीताम् न द्रक्ष्याम्यकृतश्रमः बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् सर्वथा कृतकार्योऽहम् येष्यामि सह सीतया सर्वथा कृतकार्योऽहम् येष्यामि सह सीतया बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् सर्वदा कृतकार्योऽहम् येष्यामि सह सीतया आनयिष्यामि बालङ्काम् समुत्पाट्य सरावणाम् आनयिष्यामि बालङ्काम् समुत्पाट्य सरावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः आनयिष्यामि बालङ्काम् समुत्पाट्य सरावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाताथ वेगेन वेगवान विचारयन् उत्पपाताथ वेगेन वेगवान विचारयन् सुपर्णमिव चात्मानम् मेने स कपिकुञ्जरः सुपर्णमिव चात्मानम् मेने स कपिकुञ्जरः उत्पपाताथ वेगेन वेगवान विचारयन् सुपर्णमिव चात्मानम् मेने स कपिकुञ्जरः समुत्पतति तस्मिंस्तु वेगाते नगरोहिणः समुत्पतति तस्मिंस्तु वेगाते नगरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समुत्पतति तस्मिंस्तु वेगाते नगरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः मुमोच च शिलाशैलो विशाला सुमनःशिलाः मध्यमेनाचिषा जुष्टो धूमराजीरिवानरः गिरिणा पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः समहासत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवी पूरयामास दिशश्चोपवनानि च शिरोभिर्ऋतुभिः सर्पा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकम् घोरम् ददंशो दशनैः शिलाः तास्तदा सविषयद्रष्टाः कुपितैस्तैर्महाशिलाः जज्वलुपावको दीप्ता बिविदुश्च सहस्रदा यानि चौषधजालानि तस्मिन् जातानि पर्वते
विषज्ञान्यपि नागानाम् नशे गुशमितम् विषम् विद्यतेयम् गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्प्रेतुश्रीगणैः सह पानभूमिगतम् हित्वा हैममासवभाजनम् पात्राणि च महार्हाणि करकांशहिरण्मयान् लेह्यानुचावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश कनकत्सरून् कृतकण्ठगुणाक्षीभा रक्तमाल्यानुलेपनाः रक्ताक्षा पुष्कराक्षाश्च गगनम् प्रतिपेदिरे हारनूपुरकेयूर पारिहार्यतरा स्त्रियः विस्मितासस्मितास्तुः आकाशे रमणैः सह दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः सप्रियासस्तुराकाशे वीक्षाम् चक्रुश्च पर्वतम् शुश्रुवुश्च तदा शब्दम् ऋषीणाम् भावितात्मनाम् चारणानाम् च सिद्धानाम् सितानाम् विमले परे एष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितिक्षति महावेगः सागरम् मकरालयम् रामार्थम् वानरार्थम् च चिकीर्षन् कर्म दुष्करम् समुद्रस्य परम् पारम् दुष्प्रापम् प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषाम् तपस्विनाम् तमप्रमेयम् ददृशुः पर्वते वानरर्षभम् मृदुवे च सरोमाणि चकम्पे चाचलोपमः ननादसु महानादम् समहानिवतो यदः आनुपूर्वेण वृत्तम् च लाङ्गूलम् रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् तस्य लाङ्गूलमाविद्धम् आत्मवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहु संस्तम्भयामास महापरिगसन्निभौ ससाद च कपिकट्याम् चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमान् तत्रैव च शिरोधराम् तेजसत्त्वम् तथा वीर्यम् आविवेश स वीर्यवान् मार्गमालोकयन् दूरात् ऊर्ध्वम् प्रणिहिते क्षणः रुरोदहृदये प्राणान् आकाशमालोकयन् पद्भ्याम् दृढमवस्थानम् कृत्वा स कपिकुञ्जरः निकुञ्जकर्णौ हनुमान् उत्पतिष्यन् महाबलः वानरान् वानरश्रेष्ठ इदम् वचनमब्रवीत् यदा राघवनिर्मुक्तः शरश्वसनविक्रमः गच्छेतद्वद्गमिष्यामि लङ्काम् रावणपालिताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायाम् जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि मृतश्रमः बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् सर्वदा कृतकार्योऽहम् एष्यामि सह सीतया आनयिष्यामि वा लङ्काम् समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपादात वेगेन वेगवान विचारयन् सुपर्णमिव चात्मानम् मेने स कविकुञ्जरः समुत्पतति तस्मिंस्तु वेगातेन गरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतु समन्ततः।